नमः। श्रीमद्वाल्मीकीये श्रीमद्रामायणे सुन्दरकाण्डे नवमः सर्गः। तस्यालय वरिष्ठस्य मध्ये विपुलमायतम् ददर्श भवनश्रेष्ठम् हनुमान् मारुतात्मजः। अर्धयोजन विस्तीर्णमायतम् योजनम् महतु भवनम् राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम्। मार्गमाणस्तु वैदेहीम् सीतामायतलोचनाम् सर्वतः परिचक्राम हनुमानरिसूदनः। उत्तमम् राक्षसावासम् हनुमानवलोकयन् आससाराथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम्। चतुर्विषाणैर्गिरदैः त्रिविषाणैस्तथैव च परिक्षिप्तमसम्बाधम् रक्ष्यमाणमुदायुधैः। राक्षसेभिश्च पत्नीभिः रावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतम्। तन्नक्रमकराकीर्णम् तिमिङ्गलशशाकुलम् वायुवेगसमाधूतम् पन्नगैरिव सागरम्। याहि वैश्रवणे लक्ष्मीः याचेन्द्रे हरिवाहने सा रावणगृहे सर्वा नित्यमेवानपायिनी। या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा रुद्धी रक्षो गृहेष्विह। तस्य हर्म्यस्य मध्यस्थम् वेश्मजान्यत् सुनिर्मितम् बहुनिर्योह सङ्कीर्णम् ददर्श पवनात्मजः। ब्रह्मणोऽर्थे कृतम् दिव्यम् दिवि यद्विश्वकर्मणा विमानम् पुष्पकम् नाम सर्वरत्नविभूषितम्। परेण तपसा लेभे यत्कुबेरः पितामहात् कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः। ईहामृगसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराजितम् स्तम्भैः प्रदीप्तमिव च श्रिया। मेरुमन्दरसङ्काशैः उल्लिखद्भिरिवाम्बरम् कूटाकारैः शुभाकारैः सर्वतः समलङ्कृतम्। ज्वलनार्कप्रतीकाशम् सुकृतम् विश्वकर्मणा हेमसोपानसंयुक्तम् चारुप्रवरवेदिकम्। जालवातायनैर्युक्तम् काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकम्। विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिः तलेनाभिविराजितम्। चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तम् आदित्यतरुणोपमम्। कूटाकारैर्वराकारैः विविधैः समलङ्कृतम्। विमानम् पुष्पकम् दिव्यम् आरुरोह महाकविः। तत्रस्थः सतदा गन्धम् पानभक्ष्यान्नसम्भवम् दिव्यम् सम्मूर्च्छितम् जिघ्रत् रूपवन्तमिवानिलम्। सगन्धस्तम् महासत्त्वम् बन्धुर्बन्धुमिवोत्तमम्। इत एहीत्युवाचेव तत्र यत्र स रावणः ततस्ताम् प्रस्थितः शालाम् ददर्श महतीम् शुभाम्। रावणस्य मनः कान्ताम् कान्तामिव वरत्रियम् मणिसोपानविकृताम् हेमजालविभूषिताम् स्फाटिकैरावृततलाम् दन्तान्तरितरूपिकाम्। मुक्ताभिश्च प्रवालैश्च रूप्यचामीकरैरपि विभूषिताम् मणिस्तम्भैः सुबहुस्तम्भभूषिताम्। समैः रुधिविरच्युच्चैः समन्तात् सुविभूषितैः स्तम्भैः पक्षैरिवाच्युच्चैः दिवम् सम्प्रस्थितामिव। महत्या कुधयास्तीर्णाम् पृथिवीलक्षणाङ्कया पृथिवीमिव विस्तीर्णाम् सरात्र गृहमालिनीम्। नादिताम् मत्तविहगैः दिव्यगन्धाधिवासिताम् पराध्यास्तरणोपेताम् रक्षोऽधिपनिषेविताम्। धूम्रामगरुधूपेन विबलाम् हंसपाण्डुराम् चित्राम् पुष्पोपहारेण कल्माषीमिव सुप्रभाम्। मनःसंह्वादजननीम् वर्णस्यापि प्रसादिनीम् ताम् शोकनाशिनीम् दिव्याम् श्रियः सञ्जननीमिव। इन्द्रियाणीन्द्रियार्थैस्तु पञ्चभिरुत्तमैः तर्पयामासमादेव तदा रावणपालिता। स्वर्गोऽयम् देवलोकोऽयम् इन्द्रस्येयम् पुरी भवेत् सिद्धिर्वेयम् पराहि स्यात् इत्यमन्यतमारुतिः। प्रध्यायतैवापश्यत् प्रदीप्तान्तस्त
प्रदीप्तांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैः देवरेण पराजितान् दीपानाम् च प्रकाशेन तेजसा रावणस्य च अर्चिद्भिर्भूषणानाम् च प्रदीप्तेत्यभ्यमन्यत ततो पश्यत्कुधासीनम् नानावर्णाम्बरस्रजम् सहस्रम् वरनारीणाम् नानावेशविभूषितम् परिवृत्तेऽर्धरात्रे तु पाननिद्रावशङ्गतम् क्रीडित्वोपरतम् रात्रौ सुश्वापबलवत्तदा तत्प्रसुप्तम् विररुचे निःशब्दान्तरभूषणम् निःशब्दहंसभ्रवरम् यथा पद्मवनम् महतु तासाम् संवृतदन्तानि मीलिताक्षीणि मारुतिः अपश्यत्पद्मगन्धीनि वदनानि सुयोषिताम् प्रबुद्धानि वपद्मानि तासाम् भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बभुस्तदा इमानि मुखपद्मानि निगतम् मत्तषट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इति चामन्यत श्रीमान् उपपत्या महाकविः मेनेहि गुणदस्तानि सभानि सलिलोद्भवैः सा तस्य शुशुभेशाला ताभिः स्त्रीभिर्विराजिता शारदेव प्रसन्नाद्यौः ताराभिरभिशोभिता स च ताभिः परिवृतः शुशुभे राक्षसाधिपः यथा ह्युडुपतिः श्रीमान् ताराभिरभिसंवृतः यास्यवन्तेऽम्बरात्ताराः पुण्यशेषसमावृताः इमास्ताः सङ्गताः कृत्स्ना इति मेने हरिस्तदा ताराणामिव सुव्यक्तम् महतीनाम् शुभार्चिषाम् प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् व्यावृत्तगुरुपेन प्रकीर्णवरभूषणाः पानव्यायामकालेषु निद्रावहृतचेतसः व्यावृत्ततिलकाः काश्चिद्दुद्ध्रान्तनूपुराः पार्श्वे गलितहाराश्च काश्चित् परमयोषितः मुक्ताहारावृताश्चान्यः काश्चिद्विस्त्रस्तवाससः व्याविद्धरशनादावाः किशोर्य इव वाहिताः सकुण्डलधराश्चान्या विच्छिन्नवृदितस्रजः गजेन्द्रवृदिताफुल्लाः लता इव महावहे महावने चन्द्रांशिकिरणाभाश्च हाराः कासाञ्चिदुत्कटाः हंसा इव बभुः सुप्ताः स्तनमध्येषु योषिताम् अपरासाञ्च वैडूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासाम् चक्रवाका इवाभवन् हंसकारण्डवाकीर्णाः चक्रवाकोपशोभिताः आपगा इव तारेजुः जघनैः पुलिनैरिव किङ्किणीजालसङ्कोशाः ताहैव विपुलाम्बुजाः भावग्राहाय शस्तीराः सुप्ता नद्यैवा बभुः मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुद्भूषणानीव शुभाभूषणराजयः अंशुकान्ताश्च कासाञ्चित् मुखमारुतकम्पिताः उपरि वक्त्राणाम् व्याधूयन्ते पुनः पुनः ताः पदाका इवोद्धूता पत्नीनाम् रुचिरप्रभाः नानावर्णसुवर्णानाम् वक्त्रमूलेषु रेजिरे ववल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषाम् मुखमारुतसंसर्गात् मन्दम् मन्दम् सुयोषिताम् शर्करातवगन्धैश्च प्रकृत्यासुरभिः सुखः तासाम् वदननिःश्वासः विषेवे रावणम् तदा रावणाननशङ्काश्च काश्चिद्रावणयोषितः मुखानि स्मतपत्नीना उपाजिघ्रन् पुनः पुनः अत्यर्थम् सक्तमनसो रावणे तावरस्त्रियः अस्वतन्त्रास्तपत्नीनाम् प्रियमेवाचरंस्तदा बाहूनुपनिधायान्याः पारिहार्यविभूषितान् अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे अन्या वक्षसि चान्याः स्याः तस्याः काश्चित् पुनर्भुजम् अपरात्वङ्कमन्यस्याः तस्याश्चाप्यपराभुजौ ऊरुपार्श्वकटे पृष्ठम् अन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्गः निविष्टाङ्ग्यः मदस्नेहवशानुगाः
अन्योन्यभुजसूत्रेण स्त्रीबालाग्रथिता हि सा मालेवग्रथिता सूत्रे शुशुभे मत्तषट्पदा लतानाम् माधवे वाति फुल्लानाम् वायुसेवनात् अन्योन्यमालाग्रथितम् संसक्तकुसुमोच्चयम् व्यतिवेष्टेत संस्कन्धम् अन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतम् स्त्रीवनम् रावणस्य तत् उचितेष्वपि सुव्यक्तम् न तासाम् योषिताम् तदा विवेकश्चक्य आधातुम् भूषणाङ्गाम्बरस्रजाम् रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रैक्षन्ता निमिषा इव राजर्षिपितृदैत्यानाम् गन्धर्वाणाम् च योषितः राक्षसानाम् च याः कन्याः तस्य कापवशम् गताः युद्धकामेन ताः सर्वा रावणेन हृताः स्त्रियः समदामदनेनैव मोहिताः काश्चिदागताः न तत्र काचित् प्रमदा प्रसह्य वीर्योपपन्नेन गुणेन लब्धा न चान्यकामापि न चान्यपूर्वा विना वराहाञ्जनकात्मजाम् ताम् न चाकुलीना न च हीनरूपा न दक्षिणा नानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी इमा यथा राक्षसराजभार्या सुजातमस्येति हि साधुबुद्धेः पुनश्च सो चिन्तयदा यदात्तरूपः ध्रुवम् विशिष्टा गुणतो हि सीता अथायवस्याम् कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 9 सर्गः। ओम् तत्सत्।